वक्षस्ताडनमन्तकस्य कठिनापस्मारसम्मर्दनम् भूभृत्पर्यटनम् नमत्सुरशिरः कोटीरसङ्घर्षणम् कर्मेदं मृदुलस्य तावकपदद्वन्द्वस्य गौरीपते मच्चेतो मणिपादुका विहरणं शंभो सदांगी कुरु वक्षस्ताडनमन्तकस्य कठिनापस्मारसम्मर्दनम् भूभृत्पर्यटनम् नमत्सुरशिरः कोटीरसङ्घर्षणम् कर्मेदं मृदुलस्य तावकपदद्वन्द्वस्य गौरीपते मच्चेतो मणिपादुका विहरणं शंभो सदांगी कुरु वक्षस्ताडनमन्तकस्य कठिनापस्मारसम्मर्दनम् भूभृत्पर्यटनम् नमत्सुरशिरः कोटीरसङ्घर्षणम् कर्मेदं मृदुलस्य तावकपदद्वन्द्वस्य गौरीपते मच्चेतो मणिपादुका विहरणं शंभो सदांगी कुरु वक्षस्ताडनमन्तकस्य कठिनापस्मारसम्मर्दनम् भूभृत्पर्यटनम् नमत्सुरशिरः कोटीरसङ्घर्षणम् कर्मेदं मृदुलस्य तावकपदद्वन्द्वस्य गौरीपते मच्चेतो मणिपादुका विहरणं शंभो सदांगी कुरु वक्षस्ताडनमन्तकस्य कठिनापस्मारसम्मर्दनम् भूभृत्पर्यटनम् नमत्सुरशिरः कोटीरसङ्घर्षणम् कर्मेदं मृदुलस्य तावकपदद्वन्द्वस्य गौरीपते मच्चेतो मणिपादुका विहरणं शंभो सदांगी कुरु वक्षस्ताडनमन्तकस्य कठिनापस्मारसम्मर्दनम् भूभृत्पर्यटनम् नमत्सुरशिरः कोटीरसङ्घर्षणम् कर्मेदं मृदुलस्य तावकपदद्वन्द्वस्य गौरीपते मच्चेतो मणिपादुका विहरणं शंभो सदांगी कुरु वक्षस्ताडनमन्तकस्य कठिनापस्मारसम्मर्दनम् भूभृत्पर्यटनम् नमत्सुरशिरः कोटीरसङ्घर्षणम् कर्मेदं मृदुलस्य तावकपदद्वन्द्वस्य गौरीपते मच्चेतो मणिपादुका विहरणं शंभो सदांगी कुरु
वक्षस्ताडनमन्तकस्य कठिनापस्मारसम्मर्दनम् भूभृत्पर्यटनम् नमत्सुरशिरः कोटीरसङ्घर्षणम् कर्मेदं मृदुलस्य तावकपदद्वन्द्वस्य गौरीपते मच्चेतो मणिपादुका विहरणं शंभो सदांगी कुरु वक्षस्ताडनमन्तकस्य कठिनापस्मारसम्मर्दनम् भूभृत्पर्यटनम् नमत्सुरशिरः कोटीरसङ्घर्षणम् कर्मेदं मृदुलस्य तावकपदद्वन्द्वस्य गौरीपते मच्चेतो मणिपादुका विहरणं शंभो सदांगी कुरु वक्षस्ताडनमन्तकस्य कठिनापस्मारसम्मर्दनम् भूभृत्पर्यटनम् नमत्सुरशिरः कोटीरसङ्घर्षणम् कर्मेदं मृदुलस्य तावकपदद्वन्द्वस्य गौरीपते मच्चेतो मणिपादुका विहरणं शंभो सदांगी कुरु वक्षस्ताडनमन्तकस्य कठिनापस्मारसम्मर्दनम् भूभृत्पर्यटनम् नमत्सुरशिरः कोटीरसङ्घर्षणम् कर्मेदं मृदुलस्य तावकपदद्वन्द्वस्य गौरीपते मच्चेतो मणिपादुका विहरणं शंभो सदांगी कुरु